बालकः कः बालकः सः बालकः सः बालकः बालकाः बालकः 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 बालकाः ते बालकाः ते बालकाः सः बालकः ते बालकाः ते बालकाः सैनिकः कः सैनिकः सः सैनिकः उत्तमम् सः सैनिकः सैनिकाः ते सैनिकाः ते सैनिकाः के सैनिकाः ते सैनिकाः उत्तमम् कः वैद्यः सः वैद्यः उत्तमम् वैद्याः के वैद्याः ते वैद्याः उत्तमम् शिक्षकः कः शिक्षकः सः शिक्षकः शिक्षकाः के शिक्षकाः ते शिक्षकाः समीचीनम् कः देशभक्तः सः देशभक्तः देशभक्ताः ते देशभक्ताः समीचीनम् के देशभक्ताः ते देशभक्ताः उत्तमम् कः क्रीडाकारः सः क्रीडाकारः के क्रीडाकाराः ते क्रीडाकाराः उत्तमम् उत्तमम् कः आरक्षकः सः आरक्षकः के आरक्षकाः ते आरक्षकाः उत्तमम् के नर्तकाः सः ते नर्तकाः उत्तमम् के नर्तकाः ते नर्तकाः उत्तमम् के युवकाः गायकाः के गायकाः ते गायकाः उत्तमम् के युवकाः ते युवकाः के वृक्षाः ते वृक्षाः उत्तमम् के स्यूताः ते स्यूताः उत्तमम् के दन्तकूर्चाः ते दन्तकूर्चाः उत्तमम् के आसन्दाः ते आसन्दाः उत्तमम् बालकाः बालकाः ते के बालक बालकाः ते बालकाः उत्तमम् सैनिकाः ते सैनिकाः वैद्याः ते वैद्याः चोराः ते चोराः आसन्दाः ते आसन्दाः प्रश्नं करोतु प्रश्नः हा? ते सः बालकः कः बालकः उत्तमम् ते बालकाः के बालकाः उत्तमम् सः सैनिकः कः सैनिकः उत्तमम् ते सैनिकाः ते के सैनिकाः उत्तमम् ते सैनिकाः के सैनिकाः उत्तमम् सः वैद्यः कः वैद्यः उत्तमम् ते वैद्याः के वैद्याः उत्तमम् सः शिक्षकः कः शिक्षकः उत्तमम् सः देशभक्तः कः देशभक्तः उत्तमम् ते देशभक्ताः के देशभक्ताः सम्यक् सः क्रीडाकारः कः क्रीडाकारः ते क्रीडाकाराः के क्रीडाकाराः उत्तमम् ते आरक्षकाः
के आरक्षकाः उत्तमम्। ते नर्तकाः। के नर्तकाः उत्तमम्। ते गायकाः। के गायकाः उत्तमम्। ते युवकाः। के युवकाः ते वृक्षाः। के वृक्षाः उत्तमम्। ते स्यूताः। के स्यूताः ते दन्तकूर्चाः। के दन्तकूर्चाः आ, बालकाः। के बालकाः। ते बालकाः के सैनिकाः। ते सैनिकाः कः वैद्यः। सः वैद्यः वैद्याः। ते वैद्याः वाक्यं वदतु। सः ते। वाक्यं। सः स्यूतः हा, ते स्यूताः उत्तमम्। सः आसन्दः ते हम्म, आसन्दाः उत्तमम्। सः शिक्षकः हम्म, ते शिक्षकाः उत्तमम्। सः आरक्षकः ते आरक्षकाः उत्तमम्। सः गायकः हम्म, ते गायकाः उत्तमम्। सः छात्रः हम्म, ते छात्राः उत्तमम्। सः नर्तकः हम्म, ते नर्तकाः उत्तमम्। सम्यक्।